Thank you.
महेश्वराभ्यां नमः मम आराध्य श्री महामृत्युंजय देवताभ्यो नमः घृतस्नानं समर्पयामि घृतस्नानान्ते शुद्धोदकस्नानं देवस्य त्वा सवितुः प्रसवेष्विनोर्बाहुयलां पुष्णो हस्ताभ्यां शङ्कराभ्यां नमः घृतस्नानं समर्पयामि घृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि मधुस्नानान्ते शुद्धोदकस्नानं समर्पयामि शर्करास्नानम् अपानुरासामुद्वाय सत्त्वं सूर्ये स्कन्दकं समाहितम् अपाग्नुरस्य रोरसस्तम्भो वृणायुक्तममुपायामुदीरितो सिन्दरायुत्वा चुष्टं गृह्णाम्ये कतेजो निरिन्द्रायुत्वा चुष्टं शङ्कराभ्यां नमः शर्करास्नानं समर्पयामि महामृत्युञ्जय देवताभ्यो नमः शर्करास्नानान्ते शुद्धोदकस्नानं समर्पयामि मिलितपञ्चामृतस्नानम् उच्चामे सुन्द्रिका च मे पायश्च मे रसश्च मे कृतं च मे मधु च मे शक्तिश्च मे सवितुश्च मे कृष्णश्च मे दृष्टश्च मे चैतरं च शङ्कराभ्यां नमः उमामहेश्वराभ्यां नमः मम आराध्य श्री महामृत्युञ्जय देवताभ्यो नमः मिलितपञ्चामकृष्णानं समर्पयामि मिलितपञ्चामकृष्णानां शुद्धोदकृष्णानम् महीराणाय दक्षासि यो वः शिवतमोरसस्याः जयते हनः कुशदीरिव मातरः तस्मा अरङ्गमा भवो यक्षया यजुम्बत आपो जनयता जनाः मृतस्नानं समर्पयामि मृतपञ्चामृतस्नानान्ते शुद्धोदकस्नानं तद्गन्धोदकस्नानं त्वाङ्गाङ्गे सोमो राजाभ्यां नमः गन्धोदकस्नानं समर्पयामि महामृत्युजदेवताभ्यो नन्दीश्वराय नमः गन्धोदकस्नानं समर्पयामि गन्धोदकस्नानान्ते शुद्धोदकस्नानं समर्पयामि महामृत्युजदेवताभ्यो भवानी शङ्कराभ्यां नमः महामृत्युजदेवताः भवानी शङ्करादि देवताः प्रसन्नार्थ उमामहेश्वरस्तुतिः नमः शिवाभ्यां नवयोवनाभ्यां परस्पराश्रि वपुर्वराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमो नमः शङ्करपार्वतीभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां सरस्वत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां वृषभवाहनाभ्यां विरञ्चिविष्णुमन् दृशुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां
सरस्वतीभ्याम् जय विग्रहाभ्याम् जम्भारमुख्यै रविवन्दिताभ्याम् नमो नमः शङ्करपार्वतीभ्याम् नमः शिवाभ्याम् परमोऽस्तताभ्याम् पञ्चाक्षरीमञ्जरदन्तिभ्याम् प्रपञ्चसृष्टेस्तृतिसाम्रतेभ्याम् नमो नमः शङ्करपार्वतीभ्याम् नमः शिवाभ्याम् मतिसुन्दरीभ्याम्